वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः
धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम्
गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो
विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम्
गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे अजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो
दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः
नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो
द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः
धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम् गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिर्हस्तिमुखो द्वादशारे यजेन्द्रणम्।